क्षाणांपदये नमो नमः भुवन्तदेवायोष्ठितायोषधीनांपदये नमो नमः उच्चये पुरोषाय कृधयते लक्ष्मीनांपदये नमो नमः कृष्णवेगा यदावदे सत्त्वानांपदये नमो नमः ईश्वरभ्यो ध्यानेभ्यो नमो नमः आदत्वानेभ्यः प्रतिधानेभ्यश्च नमो नमः आयुष्यभ्यो वृद्धभ्यश्च नमो नमो सद्भ्यश्च नमो नमः आसीनेभ्यश्च यानेभ्यश्च नमो नमो सर्वभ्यो ध्यानेभ्यश्च नमो नमो षट्भ्यो धामभ्यश्च नमो नमो अश्वेभ्यो अश्वपतिभ्यश्च नमः चक्रयान्दरु अभिषेकनेति भं कालभैरवाय नमः निकुटुयन्ति ओम महाभद्रभ्यश्च नमो नमो अश्वेभ्यो अश्वपतिभ्यश्च नमः नमो भवाय नमः